सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। इति श्रीमद्भागवत महापुराणं सप्तमस्कन्धः अथ तृतीयोऽध्यायः। नारद उवाच हिरण्यकशिपो राजन् अजेयमजरामरम् आत्मानम् अप्रतिद्वन्द्वम् एकराजं व्यधित्सत सतेऽपि मन्दरद्रोण्यां तपः परमदारुणम् ऊर्ध्वबाहुर्नभो दृष्टिः पादाङ्गुष्ठाश्रितावनिः जटाधीतिभिरेजे संवर्तार्कयिवांशुभिः तस्मिन् तपस्तप्यमाने देवास्तानानि भेजिरे तस्य मूर्ध्नः समुद्भूतः सधूमोऽग्निस्तपोमयः तिर्यगूर्ध्वमदो लोकान् अपद्विश्वगीरितः चुक्षुभुर्नद्युधन्वन्तः सद्वीपादृश्च चालभूः निपेतुः सग्रहास्तारा जज्वलुश्च दिशो दश तेन तप्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुः सुराः दात्रे विज्ञापयामासुः देवदेव जगत्पते दैत्येन्द्रतपसा तप्ता दिवि स्थातुं न शक्नुमः तस्य चोपशमं भूमन् विदेहि यदि मन्यसे लोकान् यावन्नक्ष्यन्ति बलिहारास्तवाभिभूः तस्यायं किल संकल्पः चरतो दुश्चरं तपः श्रूयतां किं न विदितः तवातापि निवेदितः सृष्ट्वा चराचरम् इदं तपोयोगसमाधिना अध्यास्ते सर्वदिश्नेभ्यः परमेष्टि निजासनं तदहं वर्धमानेन तपोयोगसमाधिना कालात्मनोश्च नित्यत्वात् साधयिष्ये तथात्मनः अन्यदेतं विधास्येऽहम् अयथा पूर्वं वोजसा किमन्ये कालनिर्धूतैः कल्पान्ते वैष्णवादिभिः इति शुश्रूमनिर्बन्धं तपः परममास्थितः वितत्स्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वर तवासनं द्विजगवां पारमेष्ट्यं जगत्पते भवाय श्रेयसे भूत्यै क्षेमाय विजयाय च इति विज्ञापितो देवैः भगवानात्मभूर्नृप परीतो भृगुदक्षाद्यैः ययो दैत्येश्वराश्रमं न ददर्श प्रतिच्छन्नं वल्मीकद्रुणकीचकैः पिपीलिकाभिराचीर्णम् एतस्वं मांसशोणितं तभन्तं तपसा लोकान् यथा प्राविहितं रविं विलक्ष्य विस्मितः प्राह प्रहसन् हंसवाहनः ब्रह्मोवाच उत्तिष्ठोत्तिष्ठ भद्रं ते तपःसिद्धोऽसि काश्यप वरदोऽहमनुप्राप्तो व्रियतां ईप्सितो वरः अद्राक्षमहम् एतत्ते हृत्सारं महदद्भुतं दंशभक्षितदेहस्य प्राणाहि यस्ति शुषेरथे नैतत्पूर्वर्षयश्चक्रुः न करिष्यन्ति चापरे निरम्भुर्धारयेत् प्राणान् को वै दिव्यसमाशतं व्यवसायेन तेनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवता जितोऽहं दितिनन्दन ततस्ताशिषः सर्वा दधाम्यसुरपुङ्गव मर्त्यस्य ते अमर्त्यस्य दर्शनं नाफलं मम नारद उवाच इत्युक्त्वादिभवो देवो भक्षिताङ्गं पिपीलिकैः कमण्डलुजलेनौक्षत् दिव्येनामोघरादसा
स तत्कीचकवल्मीकात् सह ओजोबलान्वितः सर्वावयवसम्पन्नो वज्रसंहननो युवा उत्थितस्तप्तहेमाभो विभावसुरिवैदसः स निरीक्ष्याम्भरे देवं हंसवाहमवस्थितं ननाम शिरसा भूमौ तद्धर्शनमहोत्सवः उत्थाय प्राञ्जलिर्ब्रह्व ईक्षमाणो दृशा विभुं हर्षाश्रुपुलकोद्भेदो गिरा गद्गदया गृणात् हिरण्यकशिपुरुवाच कल्पान्ते कालसृष्टेन योऽन्तेन तमसावृतम् अभिव्यनग्जगदितं स्वयं ज्योतिस्वरोचिषा आत्मना त्रिवृता चेदं सृजत्यवति लुम्पति रजसत्त्वतमोधाम्नि पराय महते नमः नमाध्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणेन्द्रियमनोबुद्धि विकारिर्व्यक्तिमीयुषे त्वमीशिषे जगतस्तस्तुषश्च प्राणेन मुख्येन पतिः प्रजानां चित्तस्य चित्तेर्मन इन्द्रियाणां पतिर्महान् भूतगुणाशयेशः त्वं सप्ततन्तून्वितनोषि तन्वा त्रय्या चातुर्होत्र कविध्यया च त्वमेकात्मात्मवतामनादिः अनन्तपारः कविरन्तरात्मा त्वमेव कालो निमिषो जनानाम् आयोर्लवाद्यावयवैः क्षिणोषि कूटस्थात्मा परमेष्ट्यजो महान् त्वं जीवलोकस्य च जीवात्मा त्वत्तः परं नापरमप्यनीज तेजच्च किञ्चिद् व्यतिरिक्तमस्ति विद्या कलास्ति तनवश्च सर्वा हिरण्यगर्भोऽसि बृहत्त्रिपृष्ठः व्यक्तं विभो स्थूलमिदं शरीरं येनेन्द्रियप्राणमनोगुणां स्वं भुङ्क्षे स्थितो धामनि पारमेष्ट्य अव्यक्तात्मा पुरुषः पुराणः अनन्ताव्यक्तरूपेण येन दमखिलं ततं चिदच्चिच्छक्तियुक्ताय तस्मै भगवते नमः यदि दास्यस्यभिमतान् वरान् मे वरदोत्तम भूतेभ्यस्त्वद्विसृष्टेभ्यो मृत्युर्मा भून्मम प्रभो नान्तर्बहिर्दिवानक्तम् अन्यस्मादपि चायुधैः न भूमौ नाम्भरे मृत्युः न नरैर्न मृगैरपि व्यसुभिर्वा सुमद्भिर्वा सुरासुरमघोरगैः अप्रतिद्वन्द्वतां युद्धे ऐकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यतात्मनः तपोयोगप्रभावानां यन्नरिष्यति कर्हिचित् ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे हिरण्यकशिपुर्वरयाचनं नाम तृतीयोऽध्यायः। अथ ॐ नमो भगवते वासुदेवाय।